स्तु मङ्गलाचरणं कुरु। विश्वानि देव सवितर्तुरितानि परासुव यत्पत्रं तन्नमासुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरितिमन्तोऽष्टुयमानोऽप्यगुणो विभृजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टपञ्चाशः पाठः गतपाठः प्रवृत्तः अभूत्। अस्मिन् पाठे आदौ तावत् अस्माभिः सत्सु सत्सु दुषदुहदुह युजगच्छिरजिनीराजामुपसर्गेऽपि क्विप् इति सूत्रं पठितम्। ये धातवः अस्मिन् सूत्रे पठिताः तेभ्यः धातुभ्यः क्विप् इति प्रत्ययः भवति। उपसर्गे सति असति च सुप्युपपदे इति अर्थः दृष्टः। ततः द्युसत् उपनिषत् अण्डसूः प्रसूः मित्रद्विट् प्रद्विट् मित्रधुक् प्रधृक् गोधुक् प्रधुक् अश्वयुक् प्रयुक् वेदवित् निवित् इति इमानि उदाहरणानि दृष्टानि। किञ्च अत्रैव वार्तिकञ्च किञ्चन पठितम्। तत्र अग्र इति उपपदे ग्राम इति उपपदे च नी धातोः इति सति अग्रनी ग्रामनी इति एतत् प्रातिपदिकद्वयं यत् सिद्धं भवति तत्र सूत्रैः णत्वं प्राप्तं न भवति। अतः कारणात् अग्रग्रामाभ्यां नयतेरणो वाच्यः इति वार्तिकं पठितम्। अग्रणीः ब्राह्मणीः इति रूपद्वयं तत्र साधितम्। ततः एतावान् विषयः गते पाठे पठितः। एषः अस्माकं क्रमे अष्टपञ्चाशः पाठः गतपाठः प्रवृत्तः आसीत्। अधुना तावत् अस्माकं क्रमे नवपञ्चाशः पाठः पूर्वकृतन्तप्रकरणस्यास्य आरब्धः भवति। मन्ये प्रवृत्तं पाठमादाय भवतां विषयाणां स्पष्टता स्यादेव। तथापि यदि कोऽपि प्रश्नः तर्हि भवद्भिः प्रष्टुं शक्यः। अस्तु, तर्हि अग्रिमम् इदानीं वयं सूत्रं पठामः। अग्रे सूत्रं भवति तत्र भजोणिः इति। तत्र भजः इति पञ्चम्यन्तं भवति। णिः इति तु प्रथमान्तं भवति। विधीयमानं प्रथमान्तं भवति। सुपिस्तः इत्यतः सुपि इत्यनुवर्तते। धातोः प्रत्ययः परश्चेते अधिकाराः अत्र सम्बद्धाः भवन्ति। किञ्च सत्सु दुषदृहदुः विदविदचिदजनीराजामुपसर्गेऽपि क्विप् इत्यतः उपसर्गेऽपि इति अनयोः द्वयोः पदयोः अनुवर्तनं भवति। ततः सूत्रार्थः उच्यते सुप्युपसर्गे चोपपदे। सुपि उपसर्गे च उपपदे नाम सुबन्ते उपपदे उपसर्गे च उपपदे भजेर्णिः स्यात्। भज धातुः यः अस्ति सेवार्थकः भजसेवायामिति तेन सूत्रेण प्रकृते णि णि णिः इति प्रत्ययः भवति। णि सर्वलोपी प्रत्ययः भवति। क्विब्वत् एव तत्र णकारस्य चुटु इत्यनेन इति संज्ञा भवति। इकारस्तु उच्चारणार्थकः भवति।
किञ्च अवशिष्टः यः अपृक्तः वकारः तस्य वेरपृक्तस्य इत्यनेन लोपः भवति। किमपि न अवशिष्यते, परन्तु प्रत्ययलक्षणादिना तस्य अर्थः तु तत्र भवत्येव। अर्थः च प्रकृते कर्ता इति भवति। कर्तृर्थे कृतप्रत्ययाः भवन्ति इति उक्तत्वात्। रूपद्वयं साधनीयम् अत्र, अंशभाक् प्रभाक् इति। सुप्युपपदे अंशभाक्, उपसर्गोपपदे तत्र प्रभाक् इति रूपद्वयं भवति। तर्हि अंशं भजते नाम तत्र अंशः यः अस्ति, अंशः नाम एकप्रकारेण सचन अवयवः भागः। तर्हि अंशं भजते नाम अंशस्य प्राप्तिं करोति। अंश इति उपपदे प्रकृते भज इति धातुः णि प्रत्ययः भवति, सर्वलोपः भवति। णिः णित् अस्ति, अतः अत उपधायाः इत्यनेन सूत्रेण उपधा वृद्धिः भवति। अंश अंश अम्भाज। ततः कुत्वं भवति चोः कुः इत्यनेन तत्र अ, जकारस्य गकारः भवति, पुनः अंशभाक् भाग् इति जायते। वावसाने इत्यनेन विकल्पेन चर्तं कृत्वा अंशभाक् अंशभाग् इति रूपद्वयं सिद्धं भवति। ततः प्रभाक् इति अस्ति। प्रकृष्टतया भजते अथवा प्रकर्षेण भजते इति विग्रहे उपसर्गपूर्वकात् तत्र भज धातोः णिप्रत्ययः पूर्वदेव भवति। अन्या अन्ये च अन्याश्च सर्वापि प्रक्रिया पूर्वदेव अत्र निर्वाह्या भवति। अतः भज सेवायाम् इति एकमस्ति, भज विश्राणने इति अस्ति। परन्तु प्रकृते तदेव धातूनाम् अनेकार्थत्वात् अंशभाक् नाम अंशस्य भागं ग्रहणं करोति। अंशस्य भागग्रहणं करोति यः सः प्रकृते अंशभाक् इत्यनेन अवगन्तव्यः भवेत्। तस्य धातोः स्वीकारः अस्ति महोदय तत्र। वस्तुतः नमस्कारः। आ, नमस्कारः महोदय, क्षम्यताम्। चिन्ता न नमो नमः। कस्यापि धातु तत्र विशेषेण धातु किङ्गणीयः। धातुद्वयमस्ति किल, भाक् इति। विशेषेण कस्य गणस्य धातुः ग्राह्यः इति नास्ति खलु निर्देशः। अतः यं कमपि स्वीकुर्मः। प्र, प्रभा वादिगणे प्रभाक् इत्युक्ते प्रकर्षेण भजते इति उक्तं, परन्तु आमां आ, इत्युक्ते प्रकर्षेण भवति इति अर्थे वा किं तत्र। भज सेवाया प्रकर्षेण भजते सेवार्थः अपि अस्ति, अपि च हा, सत्यं। अ, मा कश्चित् दुःखभाग् भवेत् इति वदामः खलु। कः अर्थः तत्र हा, दुःखभाग्। मा दुःखभाग् कश्चनापि भवेत्। दुःखस्य प्राप्तिं न कुर्यात्, एतादृशः अर्थः तत्र अस्ति। अस्तु, तादृशः अर्थः धातूनाम् अनेकार्थत्वात् स्वीकरणीयः। सत्यम्। अस्तु, तदवबुद्धम्। अंशभाग् इत्युक्ते अवयवस्य अंशः न न न, भज। अंशः अंशः नाम भागः अथवा हा, अस्तु। पार्ट् अवयवः। हम्म, हम्म। तर्हि तद् भजते नाम तस्य यथा दुःखभाक् सुखभाक् तद्वत् अंशभाक् नाम अंशस्य प्राप्तिं करोति अथवा एवम्, अंशस्य अस्तु। प्राप्तिं कर्तुं योग्यः अर्हः वा अस्ति। हम्म, अस्तु। एवं रीति तच्च साक्षात् कदाचित् धातूनाम् अर्थानां समन्वयनं नापि भवति। अतः धातूनाम् अनेकार्थत्वसिद्धान्तः स्वीकरणीयः भवति अस्तु महोदय। इत्यपि अस्ति। आम्। अपि च प्रत्ययः किमस्ति तत्र णिः णिः। णिः तत्र आदिवृद्धि इष्यते इति कारणात् आदिवृद्धिः न उपधा वृद्धिः। क्षम्यताम्, उपधावृद्धिः, क्षम्यताम्, उपधावृद्धिः। आम्। वकारः वेरपृक्तस्य यत्नेन लोपः भवेत् इति कारणात् वकारः योजितः वा तत्र। वकारः किमर्थं तत्र नी इति भवति चेत्
सम्यक् भवति किल, नकारः एव भवेत्। वकारस्य का आवश्यकता? अपृक्तलोपः। यदि वा न इति दत्तं तदपि समीचीनं भवति प्रायः। हम्म, अपृक्तसंज्ञा भवति खलु तस्य। हाँ, क्विप् क्विप् अपि तत्र वकारः अस्ति, क्विबन्ते अपि वकारः अस्ति। परन्तु सः हम्म, णित् नास्ति। नित् नास्ति, परन्तु वकारस्य प्रयोजनं किमस्ति, किमपि अस्ति वा महोदय तत्र? अपृक्तसंज्ञा। तत्सत् अपृक्तसंज्ञकः सः अपेक्षितः। अपृक्तसंज्ञकाश्च पुरस्कृत्य कार्याणि सन्ति खलु अष्टाध्याय्याम् अन्यानि हाँ, कार्याणि। तदेव सन्ति वा इति पृष्टव्यम्। हा, यथा इदानीं अपृक्तत्वमादाय बहूनि तत्र आ, कार्याणि द्रष्टुं शक्नुमः। ते हल्ङ्याभ्यो दीर्घात् सुविवृतं हल्। गुणो प्रत्यय अस्ति सिजो प्रत्यय। गुणो प्रत्यय किं कथयति। हरिः सार्वधातुके गुणो भवति। हम्म। हलि पीति सार्वधातुके गुणो भवति। अप्रत्यय हलिति। हा, तदेव वस्तुतः साक्षात् प्रयोजनं तु द्रष्टव्यम्। अस्तु, अस्तु महोदय, तदेव किञ्चित् द्वितीयपि वकारपाठस्य साक्षात् प्रयोजनं चिन्तनीयम्। विच् अत्रापि वकारः अस्ति, विच् प्रत्ययः अस्ति। क्विप्। तत्र वकारस्य आ, कः प्रयोजनम् इति, यद्यपि तत् लोपः जायते किल, हम्म, वेरप्रत्ययस्य इत्यनेन लोपः जायते, तस्मात् किमपि संज्ञा अस्ति वा, संज्ञा अस्ति चेत् तत्र किमपि कार्यम् अस्ति वा इति अधुना एव प्रश्नः जातः, न जाने, तत्र पश्यामः। वस्तुतः प्रत्यय कथनं प्रयोजनं वकारस्य स्थाने यत्किमपि अन्यदपि पठितुं शक्नुयात्। यकारं पठेत्, लकारं पठेत्, क्लिप्। क्विप् एतस्य स्थाने क्लिप् इति पठेत्। णिः इत्यस्य स्थाने णलि णलि नाम वकारस्य स्थाने लकारं पठेत्। नाम प्रत्ययः कश्चन कल्पनीयः। सर्वलोपि प्रत्ययः कश्चन कल्पनीयः। अस्तु, अस्तु तस्य महोदय। अर्थः अपेक्षितः कर्ता। तत्र च केचन अनुबन्धाः योजनीयाः। यथा क्विप् अस्ति, अनुबन्धद्वयमस्ति, ककारः पकारः। तस्य कित्वात् पित्वात् च बहूनि कार्याणि सन्ति। तत्र तु पर्याप्तानि कार्याणि सन्ति। पिति परतः किति परतः च यानि कार्याणि भवन्ति तानि तु पर्याप्तानि सन्ति। परन्तु तत्रापि मम क्लेशः अस्ति, हा, कित् अस्ति पित् अस्ति, हा। निति च इत्यनेन कित्वमपि निद्वद् भवितुम् अर्हति किल, तत्र पित्वं तत्र अध्यारोपः भवति वा तत्र द्वयोः? न जाने तत्र केन कु- केन णिद्वद्भावः भवितुमर्हति। कित् निति च इत्यनेन कित्वं नाम निद् ङिति ङिति च इति तु हम्म। किति ङिति च परतः गुणनिषेधं करोति। हा, सत्यं सत्यम्, एकं तु क्षम्यतां, गुणनिषेधं करोति कित् इत्यनेन, पित् इत्यनेन गुणः भवति किल तत्र। एकक्षणम्। कृतमागतमासीत्। कि हा, हा, वदामि वा महोदय, हा, वदतु क्षम्यताम्। वदतु। न, तत्रापि मम क्लेशः अस्ति, क्विप् इत्यस्य कित् अस्ति अपि च पित् अस्ति, हा, अपि च तत्र कित् इत्यनेन गुणनिषेधः, पित् इत्यनेन तु गुणः भवति। तत्रापि मम क्लेशः, वकारः अस्ति तत्र, किमर्थं कित् अस्ति पित् अस्ति द्वयोः उपस्थितिः भवति वा एकस्मिन् प्रत्यये इति मम आमां, तत्रापि। यतः उभयोः भिन्नभिन्नप्रयोजनानि सन्ति। परन्तु उदाहरणं। यदि अस्तु, प्रायः गुणत्वम् इति न उद्दिश्य कार्यं करोति वा, यतो गुणत्वं तु न भवति कित्वात्, पित्वात् तु गुणः भवति, तत्र किं भवति इति तत्र पित्वात् गुणः न भवति, केन भवति। सार्वधातुक अर्धधातुकयोः इत्यनेन, यदि प्रत्ययः सार्वधातुकप्रत्ययः अस्ति। आर्धधातुकः क्विप् अस्ति सम्यक्। तथापि सत्यम्। हम्म।
गुणः न भवति, यतः सः कित् अपि अस्ति खलु। हा, अन्ततो गत्वा तत्र गुणः न भवति इत्येव। इति इति तर्हि केवलं गुणबाधः एव प्रयोजनमिति नास्ति। सत्यं, हा, अन्य अन्य। पकारस्य प्रयोजनं गुणबाधादिकं। पकारस्य प्रयोजनं ह्रस्वस्य पिति कृति तुक्। सत्यं तदस्ति किल महोदय। तुगागमः। ह्रस्वस्य जी। पिति, नाम पिति परतः तुगागमः भवति। स एवं खलु। आम्, केवलं अ- गुणः एव नास्ति, अत्र अन्ये कार्याणि, हा, अन्यानि कार्याणि अपि सन्ति। हा, ह्रस्वस्य भवति तत्। इदानीं विषयः अस्ति यत् प्रकृते तर्हि वकारः किमर्थः इति प्रश्नः जायेत यदि, तर्हि प्रत्यय सर्वलोपिनं प्रत्ययं वक्तुं कश्चन वर्णः तु अपेक्षितः खलु। हम्म। यतः वर्णः किमर्थं दातव्यं तस्मात् दातव्य नाम तस्य। दातव्य नाम प्रत्ययस्य सत्ता अपेक्षिता। नाम प्रत्ययः अपेक्षितः। प्रत्ययः किमर्थम् अपेक्षितः? यतः प्रत्ययेन उच्यते यः अर्थः, सः अर्थः अपेक्षितः। क्विपणि विच् इत्येतैः कः अर्थः उच्यते? कर्ता इति अर्थः उच्यते। समीचीनम्। अस्तु। यद्यपि वकारं पुरस्कृत्य तादृशं किमपि कार्यं वयं न पश्यामः, यत् ककारानुबन्धं पकारानुबन्धं च स्वीकृत्य दृष्टम् अधुनैव चिन्तितम् इति च ह्रस्वस्य प्रतिकृतितुक इति, एवं खलु। आं महोदय। तथैव वकारम् आदाय, नाम क्विपि वकारः अस्ति यः लुप्तः, तम् आदाय विशेषेण तथा साक्षात् कार्यं न दृश्यते। तर्हि अस्यां स्थितौ यदि एषा जिज्ञासा जायेत यत् वकारः किमर्थं तर्हि पठितः इति चेत् प्रत्ययः कश्चन अपेक्षितः, कल्पनीयः, अपि च अनुबन्धानाम् आश्रयार्थं कश्चन वर्णः अपेक्षितः, अतः वकारः स्वीकृतः अविशेषेण। अर्थात् क्विपि अनुबन्धद्वयं ककारः पकारः, एकः अन्यः अपि वर्णः अस्ति इकारः उच्चारणार्थः। सम्यक्। आम्। यदि अत्र कश्चन वर्णः एव न स्यात्, यस्य इति संज्ञा नास्ति, तर्हि अनुबन्धाः कस्य आलम्बनेन स्थास्यन्ति? अनुबन्धाः कदापि आकाशे वा वायौ वा स्थातुं न शक्नुवन्ति। तेषां अधिकरणम् अधिकरणम् हा, किमपि अधिकरणभूतम् आश्रयभूतम् अपेक्षितं, सः च अत्र वकारः अस्ति। तर्हि इकारः अस्ति खलु उच्चारणार्थः। अस्तु, तथा यदि वदामः तर्हि तु इकारः तु उच्चारणार्थः अस्ति, सः तु वस्तुतः नास्ति एव इति। उच्चारणसौकर्याय अस्ति इकारः तु, तस्य तु सत्ता नास्ति इत्येव चिन्तनीयम्। क व प क्वप् क्वप् इति वक्तुं क्लेशः यथा न स्यात् तथा मध्ये इकारः योजितः तावदेव। अतः प्रकृते ककारस्य पकारस्य च इति अनुबन्धद्वयस्य स्थापनाय कश्चन आधारभूतः वर्णः अपेक्षितः। तत्र यं कमपि वर्णं स्वीकर्तुं ऋषिः स्वतन्त्रः, पाणिनिः स्वतन्त्रः। अतः वकारः तत्र स्वीकृतः। अस्तु सम्यक्। अस्तु। आं अपि महोदय च वा। अपि च अपृक्तत्वात् तस्य लोपः भवति, तर्हि अपृक्तत्वात् अत्र सः अपि प्रश्नः भवति खलु, अपृक्तत्वात् कस्यचन अन्यस्य वर्णस्यापि लोपः भवितुमर्हति खलु। वकारस्य स्थाने पकारं स्वीकरोतु, लकारं स्वीकरोतु, टकारं स्वीकरोतु, किमपि तदपि एकमेव अवशिष्यते। एकाल् प्रत्ययः इत्यनेन तस्यापि अपृक्त एकाल प्रत्ययः इत्यनेन तस्यापि अपृक्तसंज्ञा भविष्यति। अतः अपृक्तत्वात् तस्यापि लोपः वक्तुं शक्यते खलु पेरपृक्तस्य इत्यनेन। किमर्थं वकारः एव इति चेत् तत्र ऋषिः स्वतन्त्रः। सः वकारं कुर्यात्, लकारं स्वीकुर्यात्, तेन तु एकः सर्वलोपि प्रत्ययः कल्पनीयः अस्ति इत्येव तस्य उद्देश्यं। सर्वलोपिनं प्रत्ययं कल्पयित्वा तत्र अनुबन्धद्वयं स्थापनीयमस्ति, किञ्च कर्ता इति अर्थः अपि अपेक्षितः अस्ति। अतः वकारपाठस्य साक्षात् अनुबन्धवत् प्रयोजनं यदि न दृश्यते तर्हि तत्र अन्यानि प्रयोजनानि सन्ति। नाम कर्ता इति अर्थः अपेक्षितः, तस्य सर्वलोपः अपेक्षितः। आम्, एते अस्मिन् प्रश्ने जाते वकारः एव किमर्थम्, अन्यः वर्णः अपि कुतः न स्वीक्रियते, तत्र तु तर्हि ऋषिः स्वतन्त्रः इत्येव वक्तव्यं मन्यः।
आं महोदय, तत्र वकारः मङ्गलवाचकः अपि अस्ति इति कारणात् वृद्धि वकारेण तत्र आदौ सूत्राणि आरब्धवान् अपि अस्ति कुत्रापि पठितम्। शब्दः मङ्गलार्थः प्रयुज्यते इति सत्यम्, प्रयुज्यते। अतः वृद्धिरेचि इत्यनेन तत्र आदौ प्रथमः हम्म, सूत्रं प्रथमं सूत्रम्। हम्म। तत्रापि पुनः एवं प्रश्नः भवति, मङ्गलार्थं वकारेण एव किं विशेषेण प्रेम अस्ति सूत्रकारस्य? विशिष्ट अस्ति न, दन्तौष्टमस्ति, किमपि वर्णः नास्ति, वकारस्य एव दन्तौष्टमस्ति। किमस्ति? तद् न, अन्ये वर्णाः सन्ति, यदि वर्गीयव्यञ्जनाः तत् सन्ति, परन्तु वकारस्य वैशिष्ट्यं किम् अस्ति इत्युक्ते हा, दन्त्यवर्णः अपि अस्ति, औष्ट्यवर्णः अपि अस्ति इति मम चिन्तनमस्ति, न जाने तत् हा, सम्यक् वा। तथा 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 न यतः तदेव मङ्गलार्थः तु तस्य कृते तु सर्वे वर्णाः समानाः, वकारः विशिष्टः अन्ये अविशिष्टाः इति न तु न सत्यं, तत् हास्यार्थं वदन्ति अस्मि अतः तत्। अन्ततः तदेव उच्यते, ऋषिः स्वतन्त्रः अत्र स्वशास्त्रसंरचने। आम्, विशेषणप्रयोजनानि तु भवन्ति एव, तत्तु अस्ति। वस्तुतः वेरपृक्तस्य इति अपि बृहत् प्रयोजनमस्ति। वेः अपृक्तः वि यत्र कुत्रापि श्रूयते, तत्र यः अपृक्तः व अवशिष्टः तस्य लोपः भवति। वि क्विप् इत्यत्र श्रूयते विः, वि इति णि इत्यत्र श्रूयते वि इति, विच् इत्यत्र श्रूयते वि इति, क्वनिप् इत्यत्र श्रूयते, बहुत्र श्रूयते। तर्हि तत्र तत्र सर्वत्र क्वनिप्, क्वनिप् न तत्र न श्रूयते, क्वनिप् न अन्यत्र श्रूयते। द्वित्राः मया परिगणिताः खलु, क्विप्, णि, विच्, विट्, एते सन्ति। अतः वेः अपृक्तस्य, तर्हि अत्रापि यदि वदामः तर्हि वेः इति त्यक्त्वा लेः अपृक्तस्य इति वदेत्, अन्यत्र अन्यत्र सर्वं लकारं पठेत्, क्विप् स्थाने क्लिप् वदेत्, णिः स्थाने णलि णलि इति वदेत्, विट् स्थाने लिट् इति वदेत्। एवं खलु, तथा सूत्रकारः तत्र स्वतन्त्रः अस्ति। हा, अस्तु तद् महोदय, किञ्चित् अस्तु। अस्ति, लकारादीनाम् अन्येषां वर्णानाम् अपेक्षा वकारे उच्चारणस्य सौकर्यं किञ्चित् अस्ति, अतः वकारमेव गृहीतवान् स्यात्, तथापि वक्तुं शक्यते तद्भवत्या उक्तम्। आं महोदय। सम्यक्, अस्तु, तर्हि अग्रिमं सूत्रम् अधुना पठामः। सूत्रमस्ति अदोनन्ने इति, स्य पदच्छेदं पश्यामश्चेत् अधः इति पञ्चमी विभक्तेः एकवचनान्तं भवति, अद्भक्षणे इति अदादिगणस्य प्रथमः धातुः विवक्षितः। ततः अनन्ने सप्तमी विभक्तेः एकवचनमस्ति, न अन्नम् अनन्नम्, तस्मिन् अनन्ने, एवं नञ् समासः अवगन्तव्यः। धातोः प्रत्ययः परश्च एते अधिकाराः अनुवर्तन्ते। किञ्च, हा पश्यन्तु, यः प्रत्ययः मया अधुनैव उक्तः सः आगच्छन्नस्ति अत्र, विट्, अस्यापि एषः अपि सर्वलोपी अस्ति। आम्। किमस्ति तत्र, जनसनखनक्रमगमो विट् उक्तवान् स्यात्, अतो निमिट् स्यात्, जनसनखनक्रमगमो गतसूत्रात् विट् अनुवर्तते, एतत् वैदिकं सूत्रं, वैदिकप्रक्रियायाः सूत्रम् इत्यतः विट् अनुवर्तते। कुत्र पाणिनिसूत्रमस्ति वा महोदय इह? आमाम्, आम्, तस्मात् विट् जनसनखनक्रमगमो विट्, अनुवर्तते वा? आमाम्, ततः विट् अस्तु। अनुवर्तते। यतः, हा पश्यन्तु, एतदस्ति द्वाषष्टं सूत्रम्, एतदस्ति अष्टषष्टं सूत्रम्, तर्हि मध्ये कानिचन सूत्राणि त्यक्तानि अभूवन् खलु, तानि प्रायः वैदिकानि सूत्राणि स्युः। अस्तु, अतः तत्र इदमपि अस्ति, जनसनखनक्रमगमो विट्, ततः विट् इति अनुवर्तते। अतः एकक्षणम्, अहं लेप्टाप् चार्जर् योजयामि, अन्यथा मध्ये कदाचित् मुञ्चयेत्।
हा तर्हि सुपिस्तः इत्यतः सुपीत्यपि अनुवर्तते सूत्रस्य अर्थः भवति एतेन लाघवेन अर्थः उक्तः अस्ति शेषपूर्णेन अर्थः उक्तः अस्ति विट् स्यात् अर्थात् सप्तम्यन्तमस्ति अनन्ये अतः किमस्ति तत् तत्रोपपदं सप्तमी स्थमित्यनेन अनन्नम् उपपदम् अस्ति तर्हि अनन्न नाम अन्नभिन्नवाचकः यः शब्दः अस्ति अन्नवाचकः यः नास्ति अन्नं च किं भवति इति वयं जानीमः तस्मिन् तादृशसुबन्ते उपपदे कीदृशं सुबन्तं यत् अन्नं न भवति अन्नवाचकं न भवति अथवा अन्नरूपं न भवति अदधातोः विट् इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति तर्हि अत्र उदाहरणं साधयामः आममत् इति आमात् इत्यस्ति आमः आमः आमौ आमाः प्रायः पुल्लिङ्गे एव अस्ति वा इति तथा एकवारं कोशं पश्य आम आमः इत्युक्ते तत्र वदामि मैंगो न वा तत् न महोदय? न कच्चा कुछ भी कच्ची चीज जो भी है षड् रोमिणानि च पाकरहितं कल्पद्रुमे कदति अपक्वम् असिद्धम् असृतं नाम यत्किमपि अस्ति यस्य पाकः न कृतः अस्ति एतादृशम् एतादृशः खाद्यपदार्थः यः पक्वः नास्ति शाकाहारे यत्किमपि मांसाहारेऽपि तथा कच्चा मांस पक्का मांस इति पक्वं मांसम् अपक्वं मांसम् इति द्विधा सर्वत्र व्यवहारः भवत्येव खलु प्राणिषु खादनं आम्। तर्हि एष आकारान्तः शब्दः भवति अ? कोऽपि पुल्लिङ्गः पुल्लिङ्गः एव किल महोदय? नपुंसकलिङ्गे अस्ति पुल्लिङ्गे अर्थभेदः अस्ति अमम् इति अस्ति वा? आमम् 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 आमम्। आमे आमानि हम्म। तर्हि आमं खादति वा आम् आमं खादामि एव तत्र एकः आम् शब्दः अस्ति अङ्गीकृतार्थे अङ्गीकृत्यर्थे आम् सः तु तत्तु अव्ययं मकारात् एतच्च अकारान्ततां भजते आम आमम् आमम् अति तत्र आम् इति तु अव्ययमस्ति किल आ इति आ, आमु इति मकारान्तम् अव्ययमस्ति यदि आम् आम् इति वदामः तर्हि तत्र मकारान्त अव्ययमस्ति। अस्तु। अव्ययम् एतत्तु आमम् इति आमम् अस्ति। अस्तु। आमम् इति। एवम्। तर्हि आमम् अति मतलब कच्चा कुछ भी खाता है कच्ची सब्जी कच्चा कुछ भी मांस इत्यादि किमपि सः आमात् भवति तर्हि आममिति कर्मण्युपपदे अद्भक्षणे इति धातोः विट् प्रत्ययः विट् सर्वलोपि टकारः टित् इति संज्ञत्वात् लुप्यते वकारस्य इकार उच्चारणार्थः वकारः वेरवृत्तस्य इत्यनेन लुप्यते हम्म। अतः आम अद् विट् सर्वलोपः सवर्णदीर्घः सुब्लुक् सवर्णदीर्घः आमाद् वावसाने इत्यनेन विकल्पेन चर्तं कृत्वा आमात् आमाद् रूपद्वयं लभ्यते एवं सस्यम् अति इति सस्यात् सस्यं सस्यं नाम तदेव वनस्पतिः हम्म। हरे पत्ते फल सब्जियां इत्यादि जो भी सस्य है तत् अति इति सस्यात् हम्म। एवं किमपि तत्र तण्डुलं तण्डुलं तु न भवेत् हा हा, सम्यक् तण्डुलः वक्तुं शक्यते तण्डुलम् अति इति तण्डुलात् सम्यक् किमपि अन्यद् उदाहरणं भवितुम् अर्हति अन्नं तु न भवेत् अन्नम् उपपदं चेत् तर्हि तु अण एव भविष्यति अतः प्रत्युदाहरणे उच्यते अनन्ये किम् अन्नादः
न अनन्ये इति किमर्थं निषेधः किमर्थम् उक्तः न अन्ये इति चेत् अन्नवाचके उपपदे यथा न स्यात् तथा प्रकृते द्रष्टव्यम् अतः तत्र तु कर्मण्यण् इत्यनेन अण् एव भवति अतः अकारः अन्ते अण्प्रत्ययस्य श्रूयते अन्नादः इति न एवमेव अवगतं एकवारं पुनः वदति वा अन्नं किमर्थं नास्ति इति? अन्नं नाम सूत्रार्थः अवगतः खलु नाम आन् अतः नाम अधः अनन्ये इति उक्तम्। हम्म, नाम अन्नं शब्दः न भवेत् इति उपपदे इति उक्तं सुबन्ते खलु। उपपदे सति अन्नभिन्नवाचक सुबन्तम् उपपदम् अपेक्षितं परन्तु तद् कीदृशम् अपेक्षितम् अन्नं न स्यात् अन्नभिन्नं किमपि स्यात् यथा आमं सस्यं तण्डुलं मुद्गं किमपि सम्यक् सत्यं। परन्तु अन्नम् इति उपपदं यदि भविष्यति तदा तु विट् न भविष्यति तदा तु अण् एव भविष्यति ओ एवं वा, अस्तु अतः अस्तु। अन्नम् अत्तिति अन्नादः अन्न उपपदे अदधातोः अण् अणः अवशिष्य उपधावृद्धिः भवति अद् इति धातोः अकारस्य आकारः अन्नादः। अन्न आदा हम्म। सवर्णदीर्घः अन्नाद विभक्तिकार्ये कृते अन्नादः इति सिद्ध्यति कणम् अत्तिति कणादः कणाद् कणाद् कणम् अत्तिति कणाद् महर्षि कणाद् दकारान्त कुत्र दत्तं महोदय कणात्? न दत्तं नैव उच्यते कणादिमहर्षिः एव अस्ति वा तत्र? हा स कणं भुक्त्वा एव जीवति वा, अस्तु। इत्येव श्रुतिः एवं वा, हा, कथा अस्ति वा महोदय तत्र? अस्ति कश्चन इतिहासः अस्ति तद्विषये एवं परन्तु अस्तु। कणादः इति दकारान्तः अपि श्रूयते हम्म। कणम् अत्ति इति कर्मण्यपदे अण् कणम् अत्ति भक्षयति स्वनामख्यात् मुनिविशेषः स च वैशेषिकदर्शनकर्ता किं भक्ष्यत्? कणम् इत्युक्ते किं भक्षति? अन्नकणं किमपि अन्नकणं वा, अस्तु। न जाने। नादः, कणादः, अस्तु। फिर राम कृष्ण निकले घर घर गली गली से अर्जुन व कर्ण जैसे योद्धा महाबली से भीषम से ब्रह्मचारी और भीम महाबली से गौतम कणाद जैमिनी ऋषिवर पतंजलि से अस्त कस्यचन कवेः हिंदी कविता स्मृता तेन तत्र षण्णामपि ऋषीणाम् अ, अन्तर्भावः कृतः अस्ति भवतु सम्यक् तर्हि स्पष्टम् एतत् सूत्रम् कणादः इति कथं भवति? तत्र कर्मणि यन् न भवति न महोदय? न भवेत् वस्तुतः कणदः, कणदः एव भवेत् किल? कणाद् कणाद् इति भवेत् कणाद् इति भवेत्। परम् कण् योगः आत्, हम्म, तस्मात् हा कणाद् अस्तु। तस्माण्णिः सत्य, अस्तु अस्तु। आमात् कणात्। कणादिति दकारान्तः स्यात् दकारान्तस्य, सत्यं परन्तु सत्यं। अकारान्तः अपि श्रूयते हा, अस्तु अस्तु, अवगतम्। अकारान्तः यदि श्रूयते तर्हि तु कृतो बहुलं बहुलत्वात् अण् वक्तव्यः यथा अणः तु एषः अपवादः अस्ति खलु अदो नन्ने इति अतः अस्तु। अग्रिमं पठम् एकक्षणम् अग्रिमकक्षायां पठामः वा महोदय? सूत्रमस्ति महोदय क्रव्येत् हा? अग्रिमकक्षायां पठामः वा? अस्तु शक्यते यथा भवन्तः वदन्ति तर्हि अस्तु लक्ष्मणन् जी लक्ष्मणजी। अस्ति वा मम किमपि क्लेशः नास्ति आचार्य। अस्तु अस्तु महोदय अस्तु अग्रिमकक्षायां इदानीं सूत्रद्वयं हा, सूत्रद्वयं पठितवन्तः किल, अतः तत्र आम् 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 अस्तु तर्हि भवतु भवतु सम्यक् तर्हि मङ्गलाचरणं कुरु
ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरहृदिमन्तोऽष्टुयमानोऽप्यगुणो विभ्रुविजयते कराम् पूर्वार्धे पञ्चमसूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे ऊनषष्ठः पाठः अथवा नवपञ्चाशः पाठः सम्पन्नतां गता अग्रिमे अग्रिमकक्षायाम् अग्रिमं विषयमादाय पुनः उपस्थितः भविष्यामः तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः